क्षेत्राय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय च वभिद्रवे च नमो वर्मिणे च वलोभिने च नमो भिल्मिने च वचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्टवे च प्रभृजाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुधिमते च नमस्तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधर्मणे च नमः श्रुत्याय च पथ्याय च नमः काव्याय च नेत्याय च नमः सूर्याय च सकस्याय च नमो नाट्याय च वैशन्ताय च नमः पूप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वाक्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च हरो हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः शिवाय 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 शिवतराय च नमस्तेभ्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रदरणाय चोद्धरणाय च नमः आधार्याय च लाभ्याय च नमः शिष्याय च भेद्याय च नमः सिंहत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः त्रिगुंशिलाय च क्षेणाय च नमः प्रवर्तिने च पुलस्त्रये च नमो गोष्ठाय च गुच्छाय च नमः स्तर्व्याय च केक्याय च नमः काप्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च गदस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशध्याय च नमो पगुणमाणाय च भिघ्नते च नमः आख्यलते च प्रख्यलते च नमो मग्गिरिभ्यो देवानां नमो विच्छिन्नभ्यो नमो